षष्ठोऽध्यायः प्रथमः पादः। षष्ठोऽध्यायः प्रथमः पादः। षष्ठोऽध्यायः प्रथमः पादः। एकाचोद्वे प्रथमस्य एकाचोद्वे प्रथमस्य एकाचोद्वे प्रथमस्य अजादेर्द्वितीयस्य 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 नन्द्राः संयोगादयः नन्द्राः संयोगादयः नन्द्राः संयोगादयः पूर्वोऽभ्यासः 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 उभे अभ्यस्तम् उभे अभ्यस्तम् उभे अभ्यस्तम् जक्षित्यादयः षट् जक्षित्यादयः षट् जक्षित्यादयः षट् तुजादीनां दीर्घोऽभ्यासस्य तुजादीनां दीर्घोऽभ्यासस्य तुजादीनां दीर्घोऽभ्यासस्य लिटिधातोरणभ्यासस्य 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 संयङ्गोः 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 श्लौ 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 चङ्गी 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 दाश्वान्साह्वान्मीढ्वांश्च दाश्वान्साह्वान्मेढ्वांश्च दाश्वान्साह्वान्मेढ्वांश्च श्यङ्गः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे शृङ्गः सम्प्रसारणं पुत्रपत्र्योस्तत्पुरुषे शृङ्गः सम्प्रसारणं पुत्रपत्र्योस्तत्पुरुषे बन्धुनि बहुव्रीहौ बन्धुनि बहुव्रीहौ बन्धुनि बहुव्रीहौ वचिस्वपि यजादीनां किति वचिस्वपि यजादीनां किति वचिस्वपि यजादीनां किति गृहिज्या वै व्यधिवष्टि विचति पृच्छति पृच्छति भृज्यतीनां गिति च गृहीज्या वै व्यधि वष्टि विचति पृच्छति पृच्छति भृज्यतीनां गिति च गृहीज्या वै व्यधि वष्टि विचति पृच्छति पृच्छति भृज्यतीनां गिति च लिट्यभ्यासस्योभयेषां नित्यभ्यासस्य भयेषां नित्यभ्यासस्य भयेषां स्वापेश्चङ्गी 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 स्वपिस्यमिव्येयां यङ्गी स्वपिस्यमि व्ययां यङ्गे स्वपिस्यमि व्ययां यङ्गे न वशः न वशः न वशः चायः की चायः की चायः की स्फायः स्फीनिष्ठायां स्फायः स्फीनिष्ठायां स्फायः स्फीनिष्ठायां स्त्यः प्रपूर्वस्य स्त्यः प्रपूर्वस्य स्त्यः प्रपूर्वस्य द्रवमूर्तिस्पर्शयोः ह्यः द्रवमूर्तिस्पर्शयोः ह्यः द्रवमूर्तिस्पर्शयोः ह्यः प्रतेश्च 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 विभाषाभ्यवपूर्वस्य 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 श्रुतं पाके श्रुतं पाके प्यायः पि प्यायः पि लिड्यङ्गोश्च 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 विभाषाश्वेः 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 नौ च संश्चङ्गोः नौ च संश्चङ्गोः नौ च संश्चङ्गोः वः सम्प्रसारणमभ्यस्तस्य च वः सम्प्रसारणमभ्यस्तस्य च वः सम्प्रसारणमभ्यस्तस्य च बहुलं छन्दसि बहुलं छन्दसि बहुलं छन्दसि चायः की चायः की अपस्पृदेथामान् ऋचुरान् ऋहुश्चिच्छुषेतित्याजश्राताः श्रुतमाशीराशीर्ताः अपस्पृधेतामान् रचुरान् ऋहुश्चित्युषेत्याजश्राताः श्रुतमाशीराशीर्ताः अपस्पृधेतामान् रचुरान् ऋहुश्चित्युषेतित्याजश्राताः श्रुतमाशीराशीर्ताः न सम्प्रसारणे सम्प्रसारणं सम्प्रसारणे सम्प्रसारणं न सम्प्रसारणे सम्प्रसारणं लिटिवयोयः लिटिवयोयः पश्चास्यान्यतरस्यां किति वश्चास्यान्यतरस्यां किति वेयः वेयः ल्यपि च ल्यपि च ज्यश्च ज्यश्च व्यश्च विभाषापरेः विभाषापरेः आदे च उपदेशे शिति आदे च उपदेशे शिति न व्योलिटि न व्योलिटि स्फुरति स्फुरत्योर्घञि स्फुरति स्फुरत्योर्घञि क्रीङ्जीनां नौ क्रीङ्गीनां नौ सिद्ध्यतेरपारलौकिके सिद्ध्यतेरपारलौकिके मीनाति मीनोति दीङ्गां ल्यपि च मीनाति मिनोति दीङ्गान् ल्यपि च विभाषा लीयतेः विभाषालीयतेः खिदेश्छन्दसि अपगुरोणमुलि चिस्फुरोर्णौ प्रजने वीयतेः विभेतेर्हेतुभये नित्यं स्मयतेः सृजिदृशोर्झल्यमकिति अनुदात्तस्य चर्दुपदस्यान्यतरस्यां शीर्षंश्छन्दसि ये च तद्धिते पद्दन्नो माश्रिहिन्निशन्यूषन् दोषन्यकैच्छकन्नुदन्नासैच्छस्प्रभृतिषु धात्वादेशः सः नो नः लोपोव्योर्वलि वेरपृक्तस्य हल्ज्ञाभ्यो दीर्घात् सुतिस्य पृक्तं हल् एङ् ह्रस्वात् सम्बुद्धेः एङ् ह्रस्वात् सम्बुद्धेः शेष्छ
शेषच्छन्दसि बहुलं शेषच्छन्दसि बहुलं शेषच्छन्दसि बहुलं ह्रस्वस्य पिति कृतितुक् ह्रस्वस्य पिति कृतितुक् ह्रस्वस्य पिति कृतितुक् संहितायां संहितायां छे च छे च आङ्माङ्गोश्च आङ्माङ्गोश्च दीर्घात् पदान्ताद्वा दीर्घात् पदान्ताद्वा इको यणचि इको यणचि यचो यवायावः एचो यवायावः वान्तोयि प्रत्यये वान्तोयि प्रत्यये धातोस्तन्निमित्तस्यैव धातोस्तन्निमित्तस्यैव क्षय्यजय्यो शक्यार्थे क्षय्यजयो शक्यार्थे त्रय्यस्तदर्थे ग्रह्यस्तदर्थे भय्यप्रवय्ये च छन्दसि भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः एकः पूर्वपरयोः अन्तादिवच्च अन्तादिवच्च षत्वतुकोरसिद्धः षत्वतुकोरसिद्धः आद्गुणः आद्गुणः वृद्धिरेचि वृद्धिरेचि एत्येतत्योट्सु एत्येधत्योट्सु आटश्च आटश्च उपसर्गादृति धातौ उपसर्गादृति धातौ वासुप्यापिशलेः वासुप्यापिशलेः औतोंशसोः औतोंशसोः इङ्गिपररूपम् इङ्गिपररूपम् ओमाङ्गोश्च ओमाङ्गोश्च उस्यपदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा नाम्रेडितस्यान्त्यस्य तु वा अकः सवर्णे दीर्घः अकः सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्यसि च वाच्छन्दसि अमिपूर्वः सम्प्रसारणाच्च एङ्गः पदान्तादति ङसि घसोश्च ऋत उत् ख्यत्यात्परस्य अतोरोरप्लुतादप्लुते हसि च प्रकृत्यान्तः पादम् अव्यादवद्यादवक्रमुरव्रतायमवन्त्वशिशु च यजुष्युरः आपो जुषाणो वृष्णो वसिष्ठे अम्बे अम्बाले अम्बिके पूर्वे आपोजुषाणो वृष्णो वसिष्ठे अम्बे अम्बाले अम्बिके पूर्वे आपोजुषाणो वृष्णो वसिष्ठे अम्बे अम्बाले अम्बिके पूर्वे अंग इत्यादौ च अनुदात्ते च कुधपरे अवपथासि च सर्वत्र विभाषा गोः अवंस्फोटायनस्य इन्द्रे च प्लुतप्रगृह्या अचिनित्यम् आङ्गोनुनासिकश्छन्दसि बहुलम् इको सवर्णे सा शाकल्यस्य ह्रस्वश्च ऋत्यकः अप्लुतवदुपस्थिते ई चाक्रवर्मणस्य दिव उत् एतत्तदोः सुलोपो कोरणे समासे हलि स्यश्छन्दसि बहुलम् सोचिलोपे चेत्पादपूरणम् सुट्कात् पूर्वः सम्परिभ्यां करोतो भूषणे समवाये च उपात् प्रत्यत्नवैकृतवाक्याध्याहारेषु किरतौ लवने हिंसायां प्रतेश्च अपाच्चतुष्पाच्छकुनिष्वालेखने कुस्तुम्बुरूणि जातिः अपरस्पराः क्रियासातत्ये गोष्पदं सेविता सेवितप्रमाणेषु आस्पदं प्रतिष्ठायाम् आश्चर्यमनित्ये वर्चस्केवस्करः अपस्करो रथाङ्ग
अपस्करोरथाङ्गम् विष्किरः शकुनौवा विष्किरः शकुनौवा ह्रस्वाच्चन्द्रोत्तरपदे मन्त्रे ह्रस्वाच्चन्द्रोत्तरपदे मन्त्रे प्रतिष्कषश्चकषेः प्रतिष्कषश्चकषेः प्रस्कन्महरिश्चन्द्रावृषि प्रस्कन्वहरिश्चन्द्रावृषि मस्करमस्करिणो वेणुपरिव्राजकयोः मस्करमस्करिणो वेणुपरिव्राजकयोः कास्तीराजस्तुन्दे नगरे कास्तीराजस्तुन्दे नगरे पारस्करप्रभृतीनि च संज्ञायाम् पारस्करप्रभृतीनि च संज्ञायाम् अनुदात्तं पदमेकवर्जम् अनुदात्तपदमेकवर्जम् कर्षात्वतो घयोन्त उदात्तः कर्षात्वतो उञ्छादीनां च उञ्छादीनां च अनुदात्तस्य च यत्रोदात्तलोपः अनुदात्तस्य च यत्रोदात्तलोपः धातोः चितः तद्धितस्य कितः तिसृभ्यो जसः चतुरः शसि सावेकाचस्तृतीयादिर्विभक्तिः अन्तोदात्तादुत्तरपदादन्यतरस्यामनित्यसमासे ऐचेच्छन्दस्य सर्वनामस्थानम् ऊडिदं पदाद्यपुम्रैद्युभ्यः अष्टनो दीर्घात् शतुरनमो नद्यजाति उदात्तयनो हल् पूर्वात् नोङ् धात्वोः ह्रस्वनुभ्यां मतो नामन्यतरस्यां ज्ञाश्छन्दसि बहुलं षट्त्रिचतुर्भ्यो हलादिः झल्युपोत्तमं विभाषा भाषायां न गोष्वंसावर्णराडङ्कृङ्कृद्भ्यः दिवो झल् नृचान्यतरस्यां तित्स्वरितं तास्यनुदात्तेङ्गितोपदेशाल्ल सर्वधातुकमनुदात्तमहन्यङ्गोः आदिः सिचोन्यतरस्यां स्वपादिहिंसामच्यनिटि अभ्यस्तानामादिः अनुदात्ते च सर्वस्य सुपि भीह्रीभ्रीहुमदजनधनदरिद्राजागरां प्रत्ययात् पूर्वं पिति लिति आदिर्नमुल्यन्तरस्याम् अचः कर्तृयके थलिच सेटीडन्तो वा नित्यादिर्नित्यम् आमन्त्रितस्य च पथिमथोः सर्वनामस्थाने अन्तश्च तवैयुगपत् क्षयो निवासे जयः करणं वृषादीनां च संज्ञायामुपमानं निष्ठा च द्व्यजनात् शुष्कधृष्टौ आशितः कर्ता रिक्ते विभाषा जुष्टार्पिते च छन्दसि नित्यं मन्त्रे युष्मदस्मदोर्गसि गञ् च यतो नावः ईडवन्दवृषं सदुहान्यतः विभाषा वेन्विन्धानयोः त्यागरागहासकुहश्वठत्
कृथानां त्यागरागः सकुः श्वठकृथानां त्यागरागः सकुः श्वठकृथानां उपोत्तमं ऋते उपोत्तमं ऋति चञ्यन्यतरस्यां चिञ्जन्यतरस्यां मतोः पूर्वमात्संज्ञायां स्त्रियां मतोः पूर्वमत्संज्ञायां स्त्रियां मतोः पूर्वमत्संज्ञायां स्त्रियाम् अन्तोवत्याः अन्तोवत्याः ईवत्याः चौ चौ समासस्य